नमस्ते प्रिय प्रेक्षकाः, अतः श्रीमदा वेदव्यासेन विरचितायाः भगवद्गीतायाः ज्ञानकर्मसन्न्यासयोगमिति चतुर्थ अध्यायात् समुद्धृतः 14तमः श्लोकः अहमत्र पठामि। न मां कर्माणि लिम्बन्ति न मे कर्मफले स्पृहा इति मां योऽभिजानाति कर्मभिः न स बध्यते। अत्र श्लोकस्य पदच्छेदः न मां कर्माणि लिम्बति न मे कर्मफले स्पृहा इति मां यः अभिजानाति कर्मभिः न सह बध्यते। अनन्तरं श्लोकस्य अन्वयः कर्माणि मां न लिम्बन्ति मे कर्मफले स्पृहा न इति मां यः अभिजानाति सः कर्मभिः न बध्यते। अन्ते श्लोकस्य सारांशश्च भगवान् कृष्णः अर्जुनं प्रति इत्थम् उपदिशति। सत्वरजस्तमोमयरूपाणि कर्माणि मां न स्पर्शयति कर्मफलस्य आसक्तिः च मयि न अस्ति इति तत्त्वं यः नरः भक्तः जानाति सः कर्मभिः न बन्धितः भवति। कर्मफलेषु अनासक्तः भूत्वा कर्म कुर्वतां कर्माणि न बन्धनानि इति श्लोकस्य सारांशः। धन्यवादः।